भक्तामरप्रणतमौलिमणिप्रभानामुद्योतकं दलितपापतमोवितानं सम्यक् प्रणम्य जिनपादयुगं युगाद वालम्बनं भवजले पततां जनाना। य संसृतसकलवाङ्मयतत्त्वबोधादुद्बुद्धबुद्धिपटुभिसुरलोकनाथे स्तोत्रे जगत्त्रयचित्तहरेरुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम्। बुद्ध्या विनापि विवृताचिदपादपीठ स्तोतुं समुद्यतमतिर्विगतत्रपोऽहं बालं विहाय जलसंस्थितमिन्दुबिम्बं मन्यक इच्छति जनः सहसा ग्रहीतुं। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्तेषामसुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रं को वा तरितुमलमम्बुनिधिम्बुजाम्बां सोऽहं तथापि तव भक्तिवशान्मुनीश कर्तुं स्तवं विगतशक्तिरपि प्रवृत्ता। प्रीत्यात्मवीर्यमविचार्य मृगो मृगेन्द्र नाभ्येति किं निजशिशो परिपालनार्थम्। अल्पश्रुतं श्रुतवतां परिहासदाम त्वद्भक्तिरेव मुखरीकुरुते बलान्मां यत्कोकिलकिल मदो मधुरं विरोति तच्चाम्रचारुकलिकानिकरे कहेतुं त्वं संस्तवेन भव सन्ततिसन्निबद्धं पापं क्षणाक्षयमुपैति शरीरभाजाम् आक्रान्तलोकमलिनीलमशेषमाशु सूर्याशु भिन्नमिव शार्वरमन्धकारं मत्वेति नाथ तव संस्तवनं मयेदमारभ्यते तनुधियापि तव प्रभावा चेतो हरिष्यति सतानलिनीदलेषु मुक्ताफलद्युतिमुपैति ननूदबिन्दु। आस्तां तव स्तवनमस्तसमस्तदोषं त्वंस्तं कथापि जगतां दुरितानि हन्ति दूरे सहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाजि। नात्यम्बुतं भुवनभूषणभूतनाथ भूतैर्गुणैर्भुवि भवन्तमभीष्टुवन्त तुल्या भवन्ति भवतो ननु तेन किं वा भूत्याशितं यैह नात्मसमं करोति। दृष्ट्वा भवन्तमनिमेषविलोकनीय नान्यत्र तोषमपुयाति जनस्य चक्षु पीत्वा पय शशिकरुदयति दुग्धसिन्धु क्षारं जलं जलनिधेरसितुङ्कैच्छेत्। येषान्तरागरुचिभिः परमाणुभिस्त्वं निर्भापितश्रीभुवनैकललामभूत तावन्त एव खलु तेन नव पृथिव्या यते समानमपरं न हि रूपमस्ति। वक्त्वं क्व ते सुरनरोरगनेत्रहारी निःशेषनिर्जितजगत्त्रितयोपमानं बिम्बं कलङ्कमलिनं क्व निशाकरस्य यद्वासरे भवति पाण्डुपलाशकल्पम्। सम्पूर्णमण्डलशशाङ्ककलाकलाप शुभ्रागुणास्त्रिभुवनं तव लङ्घयन्ति ये संश्रिता त्रिजगदीश्वरनाथमेकं कस्तान्निवारयति सञ्चरतो यथेष्टं। चित्रं किमत्र यदि ते त्रिदशाङ्गनाभिर्नित्यं मनागपि मनो न विकारमार्गं कल्पान्तकालमरुताचलिताचलेन किं मन्दराद्रिशिखरं चलितं कदाचित्। निर्धूमवर्तिरपवर्जिततैलपूरकृस्तं जगत्त्रयमिदं प्रकटीकरोषि गम्यं न जातु मरुताचलिताचलान दीपो परस्परसिनाथ जगत्प्रकाशं नास्तं कदाचिदुपयासि न राहुगम्य स्पष्टीकरोषि सहसा युगपज्जगन्ति नाभोदरोदरनिरुद्धमहाप्रभाव सूर्यातिशायि महिमाशि मुनीन्द्रलोके। नित्योदयं दलितमोहमहान्धकारं गम्यं न राहुवदनस्य न वारिदानं विभ्राजते तव मुखाब्जमनल्पकान्ति विद्योतय जगदपूर्वशशाङ्कबिम्बं। किं सर्वरीषु शशिना हि विवस्तवा वायुष्मन्मुखेन्दुदलितेषु तमस्सु नाथ निष्पन्नशालिवनशालिनि जीवलोके कार्य जलधरेर्जलभारनम्रे। ज्ञानं यथा त्वयि विभाति कृतावकाशं नैवं तथा हरिहरादिषु नायकेषु तेजास्फुरन्मनिषु याति यथा महत्त्वं नैवं तु काचशकले किरणाकुलेऽपि मन्ये वरं हरिहरादय एव दृष्टा दृष्टेषु येषु हृदयं त्वयि तोषमेतिं किं विश्रितेन भवता भुवि येन नान्य कच्छिं मनोहरति नाथ भवान्तरेऽपि। क्षीणां शतानि शतशो जनयन्ति पुत्रान् नान्यासुतं द्वतुपमं जननी प्रसूदा सर्वा दिशो ददति बानि सहस्ररश्मि प्राचेव दीगजनयति स्फुरदंशुजालं त्वामामनन्ति मुनयः परमं पुमासमादित्यवर्णममलं तमसा पुरस्तात् त्वामेव सम्यगुपलभ्य जयन्ति मृत्युं नान्य शिव शिवपदस्य मुनीन्द्रपन्था त्वामं व्ययं विभुवचिन्त्यमसङ्ख्यमाद्यं ब्रह्मानमीश्वरमनन्तमनङ्ककेतुं योगीश्वरं विदितयोगमनेकमेकं ज्ञानस्वरूपममलं प्रवदन्ति सन्ता। बुद्धस्त्वमेव बुधार्चितबुद्धिबोधा त्वं शङ्करोऽसि भुवनत्रयशङ्करत्वात् दातासि धीरशिवमार्गविधेर्विधान वक्त्वं त्वमेव भगवं पुरुषोत्तमोऽसि। तुभ्यं नमस्त्रिभुवनार्तिहराय नाथं तुभ्यं नमः शिथितलामलभूषणाय तुभ्यं नमस्त्रिजगदा परमेश्वराय तुभ्यं नमो जिनभोदधिशोषणाय। को विस्मयोऽत्र यदि नाम गुणैरशेषें त्वं संश्रितो निरवकाशतया मुनीश दोषैरुपात विविधाश्रयजातगर्वे स्वप्नान्तरेऽपि न कदाचिदपीक्षितोऽसि। उच्चैरशोकतरुसंश्रितमुन्मयूखमाभाति रूपममलं भवतो नितान्तं स्पष्टोलसत्कीर्णमस्ततमो वितानं बिम्बं रवेरिव पयोधरपार्श्ववर्ति। सिंहासने मणिमयूखशिखाविचित्रे विभ्राजते तव वपुः कनकावदातं बिम्बं वियदविलसदंशुलतावितानं तुङ्गोदयादिशिरसीवरसहस्ररश्मे कुन्दावदातचलचामरचारुशोभं विभ्राजते तव वपुः कलदोत्तकान्तम् उद्यशशाङ्कशुचिनिर्झरवारिधारमुच्चैस्तुतं सुरगिरेरिव शात्तकोम्बम्। छत्रत्रयं तव विभाति शशाङ्ककान्तमुच्चैस्थितं स्थगितभानुकरप्रतापं मुक्ताफलप्रकरजालविवृतशोभं प्रख्यापयत्त्रिजगदपरमेश्वरत्वं गम्भीरताररवपूरितदिग्विभागस्त्रैलोक्यलोकशुभसङ्गमभूतिदक्षा सद्धर्मराजजयघोषनघोषकसनखेदुर्दुभिध्वनति ते यशसा प्रवादी। मन्दारसुन्दरनमेरुसुपारिजातसन्तानकादिकुसुमोत्करवृष्टिरुद्धा गन्धोदबिन्दुशुभमन्दमरुत्प्रपाता दिव्यादिव पतति ते वचसा ततिर्वा। शुम्भत्प्रभावलयभूरिविभाविभोस्ते लोकत्रयद्युतिमतां द्युतिमाक्षिपन्ति प्रोद्यद्दिवाकरनिरन्तरभूरिसङ्ख्या दीप्त्या जयत्यपि निशामपि सौम्यसौम्यम्। स्वर्गापवर्गगममार्गविमार्गनेष्टं सद्धर्मतत्त्वकथनैकपटुस्त्रिलोक्या दिव्यध्वनिर्भवति ते विशदार्थसर्वभाषास्वभावपरिणामगुणैः प्रयोज्य। उन्नीन्द्रहेमनवपङ्कजपूज्यकान्ति पर्युलसन्नखमयूखशिखाभिरामो पादोपदानि तव यत्र जिनेन्द्रदत्ता पद्मानि तत्र विबुधा परिकल्पयन्ति। इत्थं यथा तव विभूतिरभूजिनेन्द्र धर्मोपदेशनविधौ न तथा परस्य यादृक्प्रभादिनकृतप्रहान्तकारा तादृक्कृतो ग्रहगणस्य विकाशिनोऽपि। छोत्तन्मदाविलविलोकपोलमूलमत्तभ्रमतभ्रमरनादविवृद्धकोपम् ऐरावताभमिममुत्ततमापतन्तं दृष्ट्वा भयं भवति नो भवदाक्षितानां। भिन्नेव कुम्भगलदुज्ज्वलशोणिताक्तमुक्ताफलप्रकरभूषितभूमिभाग बद्धक्रमक्रमगता हरिणाधियोऽपि नाक्रामतिक्रमयुगाचलसंसृतिन्ते। कल्पान्तकालपवनोद्धतवनिकल्पं दावानलं ज्वलितमुज्ज्वलमुत्स्फुलिङ्गं विश्वं जिगत्सुमिव सम्मुखमापतन्तं त्वन्नामकीर्तनजलं शमयत्यशेषम्। रक्तेशनसमदकोकिलकण्ठनीलं क्रोधोद्धतं फणिनमुत्पन्नमापतन्तम् आक्रामतिक्रमयुगेन निरस्तशङ्कषा त्वन्नामनागधमनीहृदयस्य वल्गत्तुरङ्गगजगर्जितभीमनादमाजो बलं बलवतामपि भूपतीनाम। उद्यद्दिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात्तमैवाशुभिदामुपैति। कुन्ताग्रभिन्नगजशोणितवारिवाह वेगावतारतरणातुरयोद्धभीमे युद्धे जयं विजितदुर्जयजेयपक्षास्त्वत्पादपङ्कजवनाशनियो लभन्ते। अम्भोनिधौ क्षुभितभीषणनक्रचक्र पाठीनपीठभयदोल्बणवाडवाङ्नो रङ्गत्तरङ्गशिखरस्थितयानपात्रस्त्रासं विहाय भवता स्मरणाद्व्रजन्ति। उद्भूतभीषणजलोदरभारभुग्ना शोच्यां दशामुपगताश्च्युतजीविताशा त्वत्पादपङ्कजरजोऽमृतदिग्धदेहा मर्त्या भवन्ति मकरध्वजतुल्यरूपा। आपादकण्ठमुरुशृङ्खलवेष्टिताङ्गां गाढं बृंहणनिगडकोटिनिघृष्टजङ्घां त्वन्नाममन्त्रमनिशामनुजा स्मरन्ताः सद्यः स्वयं विगतबन्धभया भवन्ति। मत्तद्विपेन्द्रमुग्रराजदावानला हि सङ्ग्रामवारिधिमहोदरबन्धोन्नतं तस्याशुनाशमुपयाति भयं बिभेमि यस्तावकं स्तवमिमं मतिमानधीते। स्तोत्रं सजं तव जिनेन्द्र गुणैर्निबद्धा भक्त्या मया रुचिरवर्णविचित्रपुष्पां धत्ते जनो यः कण्ठगतामजस्रं तं मानतुङ्गमवशासमुपैति लक्ष्मी तं मानतुङ्गमवशासमुपैति लक्ष्मी।